ओ अस्माकं श्रीमान गौरवजी सा परिवारस्य, रविकांत जी सा परिवारस्य, विजय जी सा परिवारस्य, विनय जी सा परिवारस्य व्याधनं घनन्तु व्याधनं घनन्तु व्याधनं घनन्तु। ओम सुदर्शन महाराज चक्र विक्रम तेजोबल सौरभी शांति सर्व जीवानंदनम सर्व जनानंदनम सर्वव्यानंदनम सर्वकुलानंदनम सर्वराजानंदनम सर्वग्रामनंदनम खेल करोड़ मुख सम्मानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमानंदनम सर्वदुःख हन हन दह दह पच पच कुट कुट शीघ्रम शीघ्रम यशकम तैलोकेषु व्याधि वैशन वर्जितम अभ्यक्षयम आरोग्यम स्वस्तिरस्तु विधीयते। श्री शांतिरस्तु तदास्तु। शिवमस्तु तदास्तु। जयमस्तु तदास्तु। नित्यमारोग्यमस्तु तदास्तु। पुष्टि पुष्टिरस्तु तदास्तु। समृद्धिरस्तु तदास्तु। कल्याणमस्तु तदास्तु। सुखमस्तु अभिवृद्धिरस्तु तदास्तु। दीर्घायुरस्तु तदास्तु। धान्यरस्तु तदास्तु। प्रभुमान सूर्य बद्री वर्धमान पुरुषोत्तम शीतल मुनि सुभृतना नेमिनाथ पारसनाथ इत्यभ्यो नमो नमः। ओम नमो रते भगवते पक्षिणं सिद्धोष्कर्मशान्ति प्रतिजय मूर्ते नमः। श्री शांतिनाथाय शांतिकाय सर्व विघ्न विनाशनाय सर्व मुक्त विनाशनाय सब क्षुद्र विनाशनाय सब छान डामा विघ्न विनाशनाय ओम ह्रां ह्रीं ह्रूं हरौं हरा अर्वस्यावशाय नमः। सर्व विघ्न शांतिं तुष्टिं पुष्टिं च कुरु कुरु वसत् स्वाहा। ओम नमो भगवतो वड्डमानस दिशाय जस चक्कम जलंतम गच्छे आयासम पायलम लोयाणम भोयाणम ज्वैवा विवादि वा रणंगणे वा थम्मणि वा मोहिनी वा सर्वजीव सत्ताणम अपराजितो वर्धमान माते सर्व रक्षा भवतु स्वाहा। ओम हुं ओम ह्रीं हंस वाहिनी मा जीवाग्रे आगच्छ आगच्छ स्वाहा। ओम ह्रीं श्रीं क्लीं संपूर्ण कल्याण मोक्ष पुष्टा भवतु स्वाहा। संपूजिकानां प्रतिपालकानां यति निशामान तपोर्धान दिशशिरसस पुरशिराज्ञा करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्ति भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र। शांति पिताक्षी शांतिनाथ भगवान की जय।